वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नम् कुरु मे देव सर्वकारेषु सर्वदा प्रणम्यं शिरसा देवम् गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षम् गजवक्त्रं चतुर्घकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराचेन्द्रम् धूम्रवर्णम् तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादश तानि नामानि त्रिसन्ध्यम् यः पठेन्दरः न च तस्य सर्वसिद्धिकर प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धन पुत्रार्थी लभते पुत्रा मोक्षार्थी लभते गतिं जपेद गणपति स्तोत्रम् षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टेभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्व गणेशस्य प्रसादतः इति श्रीनालदपुराणे सङ्कटनाशनम् गणपतिस्तोत्रम् सम्पूर्णम्